එකපාරින් හරියන ලෙස ඕනෑම ගුරුකම් කටයුත්තක් විශ්වාසවන්තව කර ගැනීමට දැන්ම අමතන්න. ඔබට මවක්සේ පිහිට වී ඇස් පණ පිට ප්‍රතිඵල පෙන්වන සෝමලතා ගුරුමෑණියෝ. ඔබගේ දැවෙන ගැටලු වල හරිහැටි දන්වා නිසි ප්‍රතිඵල ලබා ගන්න. සාධාරණ මුදලට සියලුම යන්ත්‍ර මන්ත්‍ර සහ වශී ගුරුකම් කටයුතු කර ගැනීමට දැන්ම අමතන්න. ඉමෝ වයිබර් WhatsApp සඳහා 071 73 94 252 සෝමලතා ගුරුමෑණියෝ. දේව කතා මන්ත්‍ර ශාස්ත්‍රය කොටස් 8කින් සමන්විත වෙනවා කියලා ඔයාලා හැමෝම දැනටමත් දන්නවා ඇති. වශී, ආකර්ෂණ, මෝහන, ස්තම්භන, ශාන්ති, විද්දේශන, උච්චාටන කියන මේ කොටස් අතරින් වශී කර්මයට අධිපති දේවතාවිය වෙන්නේ රති දෙවගණයි. ඒ වගේම මේ රති දෙවගණ තමයි අනන්ගෙහෙවත් කාම දෙවියන්ගේ භාර්යාව ලෙස සැලකන්නේ. ඒ වගේම ආදරයට, කායික සතුට සහ විනෝදයට අධිපතිනිය ලෙස සැලකන්නේ මේ රති දෙවගණම තමයි. කාම දෙවියන්ගේ භාර්යාව ලෙසින් අනාදිමත් කාලයක සිට වැඳුම් පිදුම් ලබන රති දේවියගේ අද ගේන මේ වශී මන්ත්‍රය සොයා ගැනීමට පවා දුර්ලභ අතිශය බලගත් වශී මන්ත්‍රයක් විදිහට සලකන්න පුළුවන්. ඔයාගේ හිතේ ඉන්න ඕනම කෙනෙක් ආකර්ෂණය කරගන්න පුළුවන් මේ මන්ත්‍රයෙන් ප්‍රතිඵල ලබන්න කරන්න තියෙන්නේ බොහොම පොඩි දෙයයි. ඔයාට කරන්න තියෙන්නේ ඔයාගේ හිතේ ඉන්න කෙනාගේ රූපය හිතේ තියාගෙන මේ සම්පූර්ණ මන්ත්‍රය දින 8ක් ශ්‍රවණය කිරීම පමණයි. ඒ වගේම ඔයා මේ මන්ත්‍රය ශ්‍රවණය කරනකොට අනිවාර්යයෙන්ම මතක තියාගන්න ඕනේ දෙයක් තමයි ඔයාගේ මුහුණ උතුරු දිශාවට තියෙන්න ඕනේ. එතකොට මේ මන්ත්‍රයේ ප්‍රතිඵල ඉක්මන් වෙනවා. ඒ වගේම මේ මන්ත්‍රයෙන් ප්‍රතිඵල දෙගුණයකින් වැඩි කරන රහසක් අද අපි ඔයාලට පළවෙනි සැරේට කියනවා. ඒ තමයි මේ රති දෙවගණ ශ්‍රී විද්‍යාවට සම්බන්ධ දේවතාවියක් නිසා ශ්‍රී යන්ත්‍රයක් මේ වීඩියෝ එකට අපි ඇතුළත් කරලා තියෙනවා. ඉතින් ඔයා මේ මන්ත්‍රය ශ්‍රවණය කරනකොට මේ වීඩියෝ එකේ තියෙන ශ්‍රී යන්ත්‍රය සහ රති දේව රූපය දිහා බලාගෙන සැබෑම භක්තියෙන් අහන්න. ඉතින් ඔයා අපි කලින් කිව්ව විදිහටම මේ දේ කරනවා නම් මේ මන්ත්‍රය සහ මේ මන්ත්‍රයේ ප්‍රතිඵල ගැන නම් කිසිම සැකයක් තියාගන්න එපා. කියලා තියෙන විදිහටම මේ දේවල් හරියටම කරනවා නම් මන්ත්‍ර වලින් ප්‍රතිඵල ලැබෙන එක පුදුම වෙන්න දෙයක් නෑ වගේම ඔයාගේ හිතේ ඉන්න කෙනාගේ හිත ගන්න එක මහ ලොකු දෙයක් නම් නෙවෙයි. මොකද මේ මන්ත්‍රය තුන් ලොවම ආකර්ෂණය කරවන මන්ත්‍රයක් විදිහට තමයි පැරණි පොත්පත්වල සඳහන් වෙන්නේ. ඉතින් ඔයාට මේ විස්තරයෙන් මේ මන්ත්‍රය ගැන සහ මන්ත්‍රය ගැන අහන්න ඕනේ විදිහ ගැන හැම දෙයක්ම දැනගන්න පුළුවන් වුණා කියලා අපි විශ්වාස කරනවා. ඉතින් මේ වගේ වටින මන්ත්‍ර දිනපතාම පළ කරන අපගේ දේවකතා YouTube නාලිකාව පහළ තියෙන subscribe button එක ටච් කරලා subscribe කරලම මන්ත්‍රයට සවන් දෙන්න කියලා ඔයාලා හැමෝගෙන්ම බොහොම කරුණාවෙන් ඉල්ලනවා. ඒ වගේම ඔයාගේ හිතේ ඉන්න කෙනාගේ ආදරය ලබා ගන්න රති දේවතාවියගේ ආශිර්වාදය ඔබට ලැබේවා කියලා අප හදවතින්ම ප්‍රාර්ථනා කරනවා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ඕම් අයිං ක්ලීම් නමෝ භගවති රති විද්දේ මහා මොහිනී කාමේශී සර්ව ලෝක වශම් කුරු කුරු ස්වාහා. ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये। महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा। ॐ ऐं क्लीं नमो भगवती रतिविद्ये महामोहिनी कामेशी सर्वलोकवशं कुरु कुरु स्वाहा।